ప్రతూర్తం వాజిన్ ప్రతూర్తమిది ప్రతూర్తం వాజిన్నాద్రవ ఆద్రవ ద్రవవరిష్టాం వరిష్టామను అను సంవతం సంవతమితి సంవతం దివితే ఏ జన్మ జన్మ పరమం పరమమంతరిక్షే అంతరిక్షే తవ తవ నాభిః నాభిః పృథివ్యాం పృథివ్యామధి అధియోనిః యోనిరిక్ ఇంద్యాఘాభ్యేరాసాభం రాసాభై యువం యువమస్మిన్ అస్మిన్ యామే యామే విషన్వసు విషన్వసు ఇతి విషన్ వసు అగ్నిం భరంతం భరంతమస్మయం అస్మయమిత్యస్మయం యోగే యోగే తవస్కారం యోగే యోగ ఇది యోగే యోగే తవస్కారం వాజే వాజే తవస్కారమితి తవస్కారం వాజే వాజే హవామహే వాజే వాజయితి వాజే వాజే హవామహితి హవామహే సఖాయ ఇంద్రం ఇంద్రమూతయే ఊతయ్యూతయే ప్రతోర్వన్యే ప్రతోర్వన్నితి ప్రతూర్వన్ ఏహి ఇష్యవక్రామన్ అవక్రామన్నషష్ఠీ అవక్రామన్నిత్యవక్రామన్ నశస్తీ రుద్రస్య రుద్రస్య గాణాపత్యం గాణాపత్యం మయోభూః గాణాపత్యమితి గాణపత్యం మయోభూరేహి మయోభూరితి మయః భూః ఏహి ఇహ్యురు ఉర్వంతరిక్షం అంతరిక్షం వీహి స్వస్తిగం యోతిః స్వస్తిగం యోతిరభాయాని స్వస్తిగం యోతిరితి స్వస్తి గౌం యోతిః అభాయాని కృణ్వన్ కృణ్వన్ పూష్ణా పూష్ణా సయుజా సయుజా సహ సయుజేతి స ఇదా సహ పృథివ్యా సతస్థాత్ సతస్థాదగ్నిం సతస్థాదితి సతస్థాత్ అగ్నిం పూరీష్యం పురీష్యమంగిరస్వత్ అంగిరస్వదాభార ఆభార భరాచ్ఛ అచ్చేమ ఇమో భరిష్యామ భరిష్యామ ఇతి భరిష్యామ అంబగ్ని అగ్నిరుషసాం ఉషసామగ్రం అగ్రామక్ష్యత్ అక్షదను అన్వహాని అహాని ప్రథమ ప్రథమో జాతవేదా జాతవేదా ఇది జాత వేదా అనుసూర్యస్య సూర్యస్య పురుత్రా పురుత్రా చ పురుత్రేతి పురుత్రా చ రశ్మీ రశ్మీనను అనుద్యావా పృథివీ ద్యావా పృథివీ ఆదగంథ ద్యావా పృథివీ ఇది ద్యావా పృథివీ ఆతగంథ తతంతేతి తతంథ ఆగత్య వాజీ ఆగత్యేత్యాగత్య వాజ్యధ్వానం అధ్వానాం సర్వాః సర్వా మృధాః మృధోవి విధూనుతే ధూనుత ఇతి ధూనుతే అగ్నీయం సధస్తే సధస్తే మహతి సధస్త ఇతి సధస్తే మహతి చక్షుషా చక్షుషాని విచీకీషతే చికీషత ఇతి చికీషతే ఆక్రమ్య వాజిన్ ఆక్రమ్యేత్యాక్రమ్య వాజిన్ పృథివీం పృథివీమగ్ని అగ్నిమిచ్చ ఇచ్చ రుచా త్వమితి త్వం భూమేర్వృత్తాయ వృత్తాయ నః నో బ్రూహి బ్రూహియతాః యతఃఖనేమ ఖనేమతం తం వయం వయమితి వయం ద్యౌస్తే తే పృష్ఠం పృష్ఠం పృథివీ పృథివీ సతస్థం సతస్థమాత్మా సతస్థమితి సతస్థం
आत्मान्तरिक्षम् अन्तरिक्षाम् समुद्रः समुद्रो योनिः योनिरिति योनिः विख्याय चक्षुषा विख्यायेति विख्याय चक्षुषा त्वम् त्वमभि अभितिष्ठ तिष्ठपृतन्यतः पृतन्यत इति पृतन्यतः उत्क्राम क्राम महते महते सौभागाय सौभागायास्मात् अस्मादास्थानात् आस्थानाद्रविनोदाः आस्थानादित्या स्थानात् द्रविनोदा वाजिन् द्रविनोदा इति द्रविणः ताः वाजिन्निति वाजिन् वयज्ञस्याम श्याम सुमतौ सुमतौ पृथिव्याः सुमता इति सुमतौ पृथिव्या अग्निम् अग्निम् खनन्तः खनन्त उपस्थे उपस्थे अस्याः उपस्थ इत्युपस्थे अस्या इत्यस्याः उदक्रमीर् अक्रमीर्द्रविनोदाः द्रविनोदा वाजी द्रविनोदा इति द्रविणः दाः वाज्यर्वा अर्वाकाः अकस्सु अकरित्यकाः सुलोकम् लोकाम् सुकृतम् सुकृतम् पृथिव्याम् सुकृतमिति सुकृतम् पृथिव्यामिति पृथिव्याम् ततःखनेम खनेम सुप्रतीकम् सुप्रतीकमग्निम् सुप्रतीकमिति सुप्रतीकम् अग्निग्रस्वाहा स्वरुहानाः स्वरिति स्वाहा रुहाना अधि अधिनाकम् नाकमुत्तमम् उत्तममित्युत्तमम् आत्वा त्वादिघर्मि जिघर्मि मनसा मनसा घृतेन घृतेन प्रतिक्षियन्तम् प्रतिक्षियन्तम् भुवनानि प्रतिक्षियन्तमिति प्रतिक्षियन्तम् भुवनानि विश्वा विश्वेति विश्वा ऋसन्तीरश्चा तिरश्चा वयसा वयसा बृहन्तम् बृहन्तम् विचिष्ठम् विचिष्ठमन्नैः अन्नैरभसम् रभसम् दृशानम् दिशानमिति दिशानम् आ विश्वताः विश्वतः प्रत्यञ्चम् प्रत्यञ्चम् जिघर्मि जिघर्म्यरक्षसा अरक्षसा मनसा मनसा तत् तद्यूषेत युषेतेति युषेत मर्यश्रेयस्पृहयद्वर्णः मर्यश्रीरिति मर्यश्रीः स्पृहयद्वर्ण अग्निः स्पृहयद्वर्ण इति स्पृहयत् वर्णः अग्न्यर्णा नाभिमिषे अभिमिषे तन्वाः अभिमिष इत्याभिमिषे तन्वा जद्भूराणः जद्भूराण इति जद्भूराणः परिवाजपतिः वाजपतिः कविः वाजपतिरिति वाजपतिः कविरग्निः अग्निर्हव्यानि हव्यान्यक्रमीत् अक्रमीदित्यक्रमीत् ददद्रत्नानि रत्नानि दाशुषे दाशुष इति दाशुषे परित्वा त्वाग्ने अग्ने पुरम् वरपुरम् वयम् वयम् विप्रम् विप्राम् सहस्य सहस्य धीमहि धीमहीति धीमहि द्विषद्वर्णम् दिवे दिवे द्विषद्वर्णमिति द्विषति वर्णम् दिवे दिवे भेत्तारम् दिवे दिव इति दिवे दिवे भेत्तारम् भङ्गुरावताम् भङ्गुरवतामिति भङ्गुरवताम् त्वमग्ने अग्ने द्युभिः युभिराशुसुक्षणीः युभिर्युभिः आशुसुक्षणीरभ्यः अभ्योऽश्मानः अश्मानस्तेभ्यः अश्मानस्त्वरि परीति परि वनेभ्य ओषधीभ्यः ओषधीभ्यो नृणाम् नृणान् ऋपते नृपते जायसे नृपत इति नृपते जायसे शुचिः शुचिरिति शुचिः पृथिव्याः सदस्थाः सदस्थादग्निम् सदस्थादिति सध
स्तापि अग्निम् पूरीष्यम् पुरीष्यामङ्गिरस्वति अङ्गिरस्वत्खनामि खनामीति खनामि ज्योतिष्मन्तम् त्वाग्ने अग्ने सुप्रतीकम् सुप्रतीकमजस्रेण सुप्रतीकमिति सुप्रतीकम् अजस्रेण भानुना भानुनादीद्यतम् दीद्यतमिति दीद्यतम् शिवम् प्रजाभ्याः प्रजाभ्यो हींसन्तम् प्रजाभ्ययिति प्रजाभ्याः अहींसन्तम् पृथिव्याः पृथिव्याः सतस्थात् सतस्थादग्निम् सतस्थादिति सतस्थात् अग्निम् पुरीष्यम् पुरीष्यमङ्गिरस्वति अङ्गिरस्वत्खनामः खनामयिति खनामः अपाम् पृष्ठम् पृष्ठमसि असि योनिः योनिरग्नेः अग्नेः समुद्रम् समुद्रमभितः अभितः पिन्वमानम् पिन्वमानमिति पिन्वमानम् बद्धमानो महान् महाच आच च पुष्करे पुष्करे दिवः दिवो मात्रजा मात्रजा वरिम्णा वरिम्णा प्रथस्व प्रथस्वेति प्रथस्व शर्म च स्थः स्थो वर्म वर्म च स्थः स्थोच्छिद्रे अच्छिद्रे बहुले अच्छिद्रे इत्यच्छिद्रे बहुले उभे बहुले इति बहुले उभे इत्युभे यजस्वती सं यजस्वती इति यजस्वती संवसाथाम् असाथाम् घृतम् घृतमग्निम् अग्निम् पुरीष्यम् पुरीष्यमिति पुरीष्यम् संवसाथाम् असाथाग्रस्वर्विदा स्वर्विदाः समीची स्वर्विदेति स्वः विदाः समीची उरसा समीची इति समीची पुरसात्मनाः त्मने यत्मनाः अग्निमन्तः अन्तर्भरिष्यन्ति भरिष्यन्ति ज्योतिष्मन्तम् भरिष्यन्ति इति भरिष्यन्ति ज्योतिष्मन्तमजस्रम् अजस्रमिति इदिति पुरीष्योऽसि असि विश्वभाराः विश्वभारा अथर्वा विश्वभारा इति विश्वभाराः अथर्वा त्वा त्वा प्रथमः प्रथमोनिः निरामन्थत् अमन्थदग्ने अग्न इत्यग्ने त्वामग्ने अग्ने पुष्करात् पुष्करादधि अध्यथर्वा अथर्वाणिः निरामन्थत अमन्थतेत्यामन्थत मोऽध्वा विश्वस्य विश्वस्य वाघताः वाघत इति वाघताः तमुत्वा ऊन्युत्यो त्वा दध्यम् दध्यम् ऋषिः ऋषिः पुत्रः पुत्र ईधे ईधे अथर्वणः अथर्वण इत्यथर्वणः वृत्रहणम् पुरन्दरम् वृत्रहनमिति वृत्रहनम् पुरन्दरमिति पुरम् दरम् तमुत्वा ऊयुत्योरम् त्वा पाच्यः पाच्यो वृषा वृषासम् समीधे ईदे दस्युहन्तामम् दस्युहन्तामिति दस्युहम् तामम् धनञ्जयाम् रणे रणे धनञ्जयमिति धनम् जयम् रणे रण इति रणे रणे सीदहोतः होतस्वे होत इति होतः स्वौ लोके ऊन्युत्यून् लोके चिकित्वान् चिकित्वान् साधया साधया यज्ञम् यज्ञाम् सुकृतस्य सुकृतस्य योनौ सुकृतस्येति सुकृतस्य योना इति योनौ देवावीर्देवान् देवावीरिति देव अवीः देवान् हविषाः हविषाः यजासि यजास्यग्ने अग्ने बृहत् बृहद्यजमाने यजमाने वयाः वयोधाः याः
अभितीनाः विहोताः होतृषदने होतृषदने विदानः होतृसदन इति होतृ सदने विदानस्तेषः तेषो दीदिवान् दीदिवाम् आसदत् दीदिवानिति दीदि पान् असदत् सुदक्षाः सुदक्ष इति सुदक्षाः अदब्धव्रतप्रमतिर्वसिष्ठः अदब्धव्रतप्रमतिरित्यदब्धव्रतप्रमतिः वसिष्ठः सहस्रम्वरः सहस्रम्वरशुचीजिह्वः सहस्रम्वर इति सहस्रम् वरः शुचीजिह्वो अग्निः शुचीजिह्व इति शुचीजिह्वः अग्निरित्यग्निः सां सीदस्व सीदस्व महान् महासि असि शोचस्व शोचस्व देवमीतामः देवमीतामः इति देव पीतामः विधूमम् धूममग्ने अग्ने अरुषम् अरुषम् मीयेद्य मीयेद्य सृज सृज प्रशस्त प्रशस्तदर्शतम् प्रशस्तेति प्रशस्त दर्शतमिति दर्शतम् अपो देवीः देवीरुप उपसृज सृज मधुमतीः मधुमतीरयक्ष्माय मधुमतीरिति मधुमतीः अयक्ष्माय प्रजाभ्याः प्रजाभ्यैति प्रजाभ्याः तासामास्थानाते आस्थानादुते आस्थानादित्या स्थानादे उज्जीहताम् जिगतामोषाधयः ओषाधयः सुविप्पलाः सुविप्पला इति सुविप्पलाः सन्ते ते वायुः वायुम् मातरिष्वा मातरिष्वा दधातु दधातोत्थानायाः उत्थानायाहृदयम् हृदयम् यदि यद्विकस्तम् विकस्तमिति विकस्तम् यो देवानाम् देवानाम् चरसि चरसि प्राणसेन प्राणसेन कस्मै कस्मै देव देववषटे वषाणस्तु अस्तु तुभ्यम् तुभ्यमिति तुभ्यम् सुजातो ज्योतिषा सुजात इति सुजातः ज्योतिषा सह सह शर्म शर्मवरूथम् परोचमासजते आसजते असदत्स्वाहा स्वरिति स्वाहा वासो अग्ने अग्ने विश्वरूपम् विश्वरूपांसम् विश्वरूपमिति विश्वरूपम् संयजस्व ययस्व विभावसो विभावसो इति विभावसो उदुतिष्ठ ऊन् तिष्ठ स्वध्वरा स्वध्वरा वा स्वध्वरेति सु अध्वरा अवानः नो देव्या देव्या धिया धियेति धिया दिशे च भासा भासा बृहता बृहता सुशुक्वनीः सुशुक्वनिराग्ने सुशुक्वनिरिति सुशुक्वनीः आग्ने अग्ने याहि याहि सुषष्टिभिः सुषष्टिभिरिति सुषष्टिभिः ऊर्ध्वपूषुणाः ऊयित्यून् सुनाः न ऊतये ऊतये तिष्ठा तिष्ठाः देवः देवो न सविता सवितेति सविता ऊर्ध्वो वाजस्य वाजस्य सनीता सनीता यत् यदञ्जिभिः अञ्जिभिर्वागद्भिः अञ्जिभिरित्यञ्जिभिः वागद्भिर्विश्वयामहे वागद्भिरिति वागद्भिः विह्वयामह इति विह्वयामहे स जातः जातो गर्भाः गर्भो असि असि रोदस्योः रोदस्योरग्ने अग्ने चारुः चारुर्विभृतः विभृत ओषधीषु विभृत इति विभृतः ओषधीषु इत्योषधीषु चित्रशिशुः शिशुः परि
परितमाग्नसि तमाग्रस्यत्तून् अत्तून्प्रा प्रमातृभ्याः मातृभ्यो अधि मातृभ्यैति मातृभ्याः अधिकमिक्रदते कमिक्रदद्गाः गा इति गाः स्थिरोभाव भवेद्वङ्गः वेद्वङ्ग आसुः वेद्वङ्गयुति वेलो अङ्गः आसुर्भव भवी वाद्यर्वन् अर्वन्नित्यर्वन् पृथुर्भव भव सुषदाः सुषदस्त्वम् सुषद इति सुषदाः त्वमग्नेः अग्नेः पुरीषवाहनः पुरीषवाहन इति पुरीष वाहनः शिवो भव भव प्रजाभ्यः प्रजाभ्यो मानुषीभ्यः प्रजाभ्यैति प्रजाभ्यः मानुषीभ्यस्त्वम् त्वमङ्गिरः अङ्गिर इत्यङ्गिरः माद्यावापृथिवी द्यावापृथिवी अभि द्यावापृथिवी इति द्यावापृथिवी अभिशोचीः शोचीयन्मा मान्तरिक्षम् अन्तरिक्षम् मा वनस्पतीम् वनस्पतीमिति वनस्पतीम् प्रैतु एतु वाजी वाजी कनिक्रदते कनिक्रदम् नानादते नानादद्रासभः द्रासभस्पत्वा पत्वे जिपत्वा भरम् अग्निम् अग्निम् पुरीष्यम् पुरीष्यम् मा पादि आद्यायुषः आयुषः पुरा पुरेति पुरा वृषाग्निम् अग्निम् वृषाणम् वृषाणम् भरम् भरम् नवाम् अपाम् गर्भम् गर्भाम् समुद्रियम् समुद्रियमिति समुद्रियम् अग्न आयाहि आयाहि याहि वीतये वीतय इति वीतये ऋताम् सत्यम् सत्यमृतम् ऋताम् सत्यम् सत्यमग्निम् अग्निम् पूरीष्यम् पुरीष्यामङ्गिरस्वत् अङ्गिरस्वद्धारामः भराम इति भरामः ओषधय प्रति प्रति मोदध्वम् मोदध्वमग्निम् अग्निमेतम् एताम् शिवम् शिवमायन्तम् आयन्तमभि आयन्तमित्या यन्तम् अभ्यत्र अत्र युष्माः युष्मा इति युष्माः यस्यन् विश्वाः यस्यन्निति वि अस्यन् विश्वा अनीराः अनीरा अमीवाः अमीवा निषीदन् निषीदन्नः निषीदन्निति निषीदन् नो अप अप दुर्मतिम् दुर्मतिम् जहि दुर्मतिमिति दुर्मतिम् जहीति जहि ओषधय प्रति प्रति गृभ्णीत गृभ्णीतपुष्पावतीः पुष्पावतीस्तु विप्पलाः पुष्पावतीरिति पुष्पावतीः सुविप्पला इति सुविप्पलाः अयम् वाः वो गर्भाः गर्भरित्तियाः ऋतुयप्रत्नम् रत्नाम् सधस्थम् सधस्थमासदत् सधस्थमिति सधस्थम् आसदत् असदित्यसदत् पाजसा पाजसा पृथुनाः पृथुना सोऽसूचानः सोऽसूचानो बाधस्व बाधस्वद्विषः द्विषो रक्षसाः रक्षसो अमीवाः अमीवा इत्यमीवाः सुशर्माणो बृहतः सुशर्माण इति सुशर्माणः बृहतः शर्माणि शर्माणि स्याम् श्यामग्नेः अग्नेरहम् अहाम् सुहवस्य सुहवस्य प्रणीतौ सुहवस्येति सुहवस्य प्रणीता इति प्रणीतौ आपो हि हिष्ठा स्थानयो भुवाः मयो भुवस्ताः मयो भुव इति मयः भुवाः ताः न गोद्ये गोद्ये दधातना
దధాతనేతి దధాతన మహేరణాయ ప్రణాయ చక్షసే చక్షసైతి చక్షసే యోవాహ శివతామః శివతామోరసాః శివతామయి శివ కామః రసస్తస్య తస్య భాజయత భాజయతేహ ఇహనాః నైతీనః ఉషతీరివ మాతరాః ఉషతీరివేత్యుషతీః ఇవ మాతర ఇతి మాతరాః తస్మాహరం అరం గమామ గమామవః వో యస్య యస్య క్షయాయ క్షయాయ జిన్వథ జిన్వథేతి జిన్వథ ఆపో జనయథ జనయథ చ చనః నైతీనః మిత్రస్సాం సృజ్య సాం సృజ్య పృథివీం సాం సృజ్యేతి సం సృజ్య పృథివీం భూమిం భూమిం చ జ్యోతిషా జ్యోతిషా సహ సహేతి సహ సుజాతం జాతవేజసం సుజాతమితి సుజాతం జాతవేజసమయక్ష్మాయ జాతవేజసమితి జాత వేజసం అయక్ష్మాయత్వా వాసం సాం సృజామి సృజామి ప్రజాభ్యః ప్రజాభ్యైతి ప్రజాభ్యః రుద్రాస్సాం సృజ్య సాం సృజ్య పృథివీం సాం సృజ్యేతి సం సృజ్య పృథివీం బృహద్ బృహజ్యోతిః జ్యోతిస్సం సమీధిరే ఈధిర ఇతీధిరే తేషాం భానుః భానురజస్రః అజస్రయిత్ ఇక్షుక్రః శుక్రో దేవేషు దేవేషు రోచతే రోచత ఇతి రోచతే సాం సృష్టాం వసుభిః సాం సృష్టామితి సం సృష్టాం వసుభిరుద్రైః వసుభిరితి వసుభిః రుద్రైర్ధీరైః ధీరైః కర్మణ్యాం కర్మణ్యాం మృదం మృదమితి మృదం అస్త్రాభ్యాం మృద్వీం మృద్వీం కృత్వా కృత్వా సినీవాలీ కృణోతు కృణోతు తాం తామితి తా సినీవాలీ శూకపర్దా సుఖపర్దా సుకురీరా సుఖపర్దేరీషు కపర్దా సుకురీరా సోపసా సుకురీరేతీషు కురీరా సోపసేతీషు ఔపసా సా తుభ్యం తుభ్యమదితే మదితే మహీ మహ్యోఖాం ఓఖాం ముఖాం దధాతు దాతు హస్తయోః హస్తయోరితి హస్తయోః ఉఖాం కృణోతు కృణోతు శక్త్యా శక్త్యా బాహుభ్యాం బాహుభ్యామదీతిః బాహుభ్యామితి బాహుభ్యాం అదీతిర్ధియా ధీయతి ధియా మాతా పుత్రం పుత్రం యథా యథోపస్థే ఉపస్థే సా ఉపస్థ ఇత్యుప స్థే సాగ్నిం అగ్నిం బిభర్తు బిభర్తు గద్భే గద్భ ఏత్యా మఖస్య శిరాః శిరోసి అశివసావః వసావస్త్వా వాణ్వంతు కృణ్వంతు గాయత్రేణ గాయత్రేణ ఛందసా ఛందసాంగిరస్వత్ అంగిరస్వద్ధ్రువ ధ్రువాసి అసి పృథివీ పృథివ్యాసి అసి ధారయ ధారయామయి మయి ప్రజా ప్రజాగ్నిరాయ ప్రజామితి ప్రజా రాజస్పోషం పోషం గోపత్యం గోపత్యాం సువీర్యం సువీర్యాం సజాతాన్ సువీర్యమితి సువీర్యం సజాతాన్ యజమానాయ సజాతానితి సజాతాన్ యజమానాయ రుద్రాః రుద్రాస్త్రైష్టోభేన త్రైష్టోభేనాంతరిక్షం త్రైస్తోభేనేతి త్రైస్తోభేన అంతరిక్షమాదిత్యాః ఆదిత్యా జాగ్రతేన జాగ్రతేన ద్యౌర్విశ్వే
विश्वे त्वा देवाः देवा वैश्वानराः वैश्वानरा कृण्वन्तु कृण्वन्त्वानुष्टुभेन आनुष्टुभेन छन्दसा आनुष्टुभेने चारु स्तुभेन छन्दसाङ्गिरस्वति अङ्गिरस्वध्रुवा ध्रुवासि असि दिशाः दिशोऽसि अस्य दित्यै अदित्यैरास्नाः रास्नासि अस्य दीतिः अदीतिष्टे ते बिलम् बिलम् गृह्णातु गृह्णात्विति गृह्णातु कृत्वा यसा सा महीम् महीमुखाम् मुखाम् मृण्मयीम् मृण्मयीम् योनिम् मृण्मयीमिति मृतीम् योनिमग्नये अग्नय इत्यग्नये पुत्रेभ्यः प्रायच्छते अयच्छदीतिः अदीतिश्रवयान् श्रवयानिति इतीति वसावस्त्वा त्वा धूपयन्तु धूपयन्तु गायत्रेण गायत्रेण छन्दसा छन्दसाङ्गिरस्वते अङ्गिरस्वद्रुद्राः रुद्रास्त्रैष्टोभेन त्रैष्टोभेनादित्याः त्रैस्तोभेनेदित्रैस्तोभेन आदित्या जागतेन जागतेन विश्वे विश्वे त्वा त्वा देवाः देवा वैश्वानराः वैश्वानरा धूपयन्तु धूपयन्त्वानुष्टुभेन आनुष्टुभेन छन्दसा आनुस्तुभेनेत्यानु स्तुभेन छन्दसाङ्गिरस्वते अङ्गिरस्वरिन्द्राः इन्द्रो वरुणः वरुणो विष्णोः विष्णुस्त्वा त्वा धूपयतु धूपयत्विति धूपयतु अदीतिष्ट्वा त्वा देवी देवी विश्वदेवव्यावती विश्वदेवव्यावती पृथिव्याः विश्वदेवव्यवतीति विश्वदेवव्यावती पृथिव्याः सधस्थे सधस्थे अङ्गिरस्वते सधस्थ इति सधस्थे अङ्गिरस्वत्खनतु खनत्ववट अवटदेवानाम् देवानाम् त्वा त्वा पत्नीः पत्नीरद्देवीः देवीयर्विश्वदेवव्यावतीः विश्वदेवव्यावतीयः पृथिव्याः विश्वदेवव्यवतीरिति विश्वदेवव्यावतीः पृथिव्यास्वधस्थे सधस्थे अङ्गिरस्वत् सधस्थ इति सधस्थे अङ्गिरस्वद्दधतु दधतु मुखे मुखे धिषणाः धिषणाः अभि अभि इन्धताम् इन्धताम् वरोत्रीः वरोत्रीः श्रवयन्तु श्रवयन्तु घ्नाः घ्नाः पचन्तु पचन्तु जनयः जनयोच्छिन्नपत्राः अच्छिन्नपत्रा इत्यच्छिन्नपत्राः मित्रस्य चर्षणीधृताः चर्षणीधृतो वाः चर्षणीधृत इति चर्षणीधृताः अवो देवस्य देवस्य सानसी सानसीति सानसी द्युम्नम् चित्रस्रावस्तमम् चित्रस्रावस्तममिति चित्रस्रावः तमम् देवस्त्वा त्वा सविता सवितोत् उद्वपतु वपतु सुपाणिः सुपाणि स्वम् गुरिः सुपाणिरिति सुपाणिः स्वङ्गुरिस्तु बाहुः स्वङ्गुरिरिति सु अङ्गुरिः सुबाहुरुता सुबाहुरिति सु बाहुः उतशक्त्या शक्त्येति शक्त्याः अव्यथमाना पृथिव्याम् पृथिव्यामाशाः आशा दिशाः दिश आपृणा आपृणा वृणेति वृणा उत्थाय बृहति बृहती धावा भवोत् उदुतिष्ठा भूयित्यो तिष्ठध्रुवा ध्रुवात्वम् त्वमिति त्वम् मित्रैताम् एताम् ते तमुखाम् मुखाम् परि परि ददामि ददाम्यभित्यै अभित्या एषा एषा मा
मा भेदि भेदीति भेदि प्रसवस्त्वा त्वाच्छिन्दन्तु आच्छिन्दन्तु छिन्दन्तीति छिन्दन्तु आहूतिमग्निम् आहूतिमित्या हूतिम् अग्निम् प्रयुजम् प्रयुजग्रस्वाहा प्रयुजमिति प्राक्विजम् स्वाहा मनाः मना मेधाम् मेधाम् चित्तम् चित्तम् विज्ञातम् विज्ञातम् वाचः विज्ञातमिति विज्ञातम् वाचो विधृतिम् विधृतिमग्निम् विधृतिमिति विधृतिम् अग्निम् प्रयुजम् प्रयुजग्रस्वाहा प्रयुजमिति प्राक्विदम् स्वाहा प्रजापातये प्रजापातये मनवे प्रजापातये इति प्रजापातये मनवेऽग्नये अग्नये वैश्वानराय वैश्वानरायेति वैश्वानराय मासु सुभित्थाः मित्था मासु सुरीशः ऋषोऽम्ब अम्ब धृष्णु धृष्णुवीरयस्व वीरयस्वसु स्वितिषु अग्निश्च चेदम् इदम् करिष्यसः करिष्यत इति करिष्यतः ब्रह्मस्व देवी देवि पृथिवी पृथिविस्वस्तये स्वस्तय आसुरी आसुरी माया माया स्वधया स्वधया कृता कृतासि असीत्यसि जुष्टम् देवेभ्यः देवेभ्य इदम् इदमस्तु अस्तु हव्यम् हव्यमरिष्टा अरिष्टा त्वम् त्वमुत् उदीः इहि यज्ञे यज्ञे अस्मिन् अस्मिन्नित्यस्मिन् द्रुरन्नः सर्पिरासुतिः द्रुरन्न इति द्रु अन्नः सर्पिरासुतिः प्रत्नः सर्पिरासुतिरिति सर्पिः आसुतिः रत्नो होता होता वरेण्यः वरेण्य इति वरेण्यः सहसपुत्रः पुत्रो अद्भूतः अद्भूत इत्यद्भूतः परस्य अधि अधि संवतः संवतो वरान् संवत इति संवतः अवराव अभि अभ्यातरा आतरा तरेतीतरा यत्राहम् अहमस्मि अस्मितान् ताम् परव अवेत्यव परमस्याः परावताः परावतो रोहितश्वः परावत इति परावताः रोहितश्व इह रोहितश्व इति रोहित् अश्वः इहागहि आगहि गहीति गहि पुरीष्यः पुरुप्रियः पुरुप्रियोऽग्ने पुरुप्रिय इति पुरुप्रियः अग्ने त्वम् त्वमन्तारा तरा मृधाः मृध इति मृधाः यदग्ने अग्ने कानि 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 कानिचित् चिदाते आते ते दारूणि दारूणि दध्मसि दध्मसीति दध्मसि सर्वम् तत् तदस्तु अस्तु ते ते घृतम् घृतम् तत् तद्यूषस्व युषस्व यविष्ठ्या यविष्ठेति यविष्ठ्या यदत्ति अत्योपजिह्वीका उपजिह्वीका यत् उपजिह्विकेत्युपजिह्वीका यद्वम्रः वम्र अधिसर्पति अधिसर्पतीत्यति सर्पति सर्वम् तत् तदस्तु अस्तु ते ते घृतम् घृतम् तत् तज्जोषस्व युषस्व यविष्ठा यविष्ठेति यविष्ठ्या अहरहरप्रजावम् अहरहरित्यहाः अहः अप्रजावम् धरन्तः अप्रजावमित्यप्रजावम् धरन्तोऽश्वायैव अश्वायैव तिष्ठते अश्वायैवेत्यश्वाय इव तिष्ठते घासम् घासमस्मै अस्मायित्यस्मै रायस्पोषेण
ओषेण सम् समिषा इषा मदन्तः मदन्तोऽग्ने अग्नेमा माते ते प्रतिवेशाः प्रतिवेशा ऋषाम प्रतिवेशा इति प्रतिवेशाः ऋषामेति ऋषाम नाभाः पृथिव्याः पृथिव्याः समिधाने समिधाने अग्नौ समिधान इति संविधाने अग्नौ रायः रायस्पोषाहाय पोषाहाय बृहते बृहते हवामहे हवामह इति हवामहे इदम् मदम् बृहदुःखम् इदम् मदमिति इदम् मदम् बृहदुःखम् यजत्रम् बृहदुःखमिति बृहत् दुःखम् यजत्रम् येदाहारम् येदाहारमग्निम् अग्निम् पृतनासु पृतनासु ससहिम् ससहिमिति ससहिम् यास्येनाः सेना अभीत्वरीः अभीत्वरीराम् व्याधिनीः अभीत्वरीरित्यधि इत्वरीः आव्याधिनीरुगणाः आव्याधिनीरित्याः राधिनीः उगणाभृता उतेत्युता ये स्तेनाः स्तेना ये च चतस्काराः तस्करास्तान् ताग्रस्ते ते अग्ने अग्नेऽपि अपि दधामि दधाम्यास्ये आस्य इत्यास्ये दग्रष्ट्राभ्याम् मलिम्लोन् मलिम्लोन् जम्भीः जम्भीस्तस्कारान् तस्कारा उता उतेत्युता हनुभ्याग्रस्तेनान् हनुभ्यामिति हनु स्तेनान् भगवः भगवस्तान् भगव इति भगवः ताग्रस्त्वम् त्वम् खाद खादसुखादितान् सुखादितानिति सुखादितान् ये जनेषु जनेषु मलिम्लावः मलिम्लावस्तेनासाः स्तेनासस्तस्काराः तस्करावने वन इति वने ये कक्षेषु कक्षेष्वघायवाः अघायवस्तान् अघयवैत्यघयवाः ताग्रस्ते ते दधामि दधामि जम्भयोः जम्भयोरिति जम्भयोः यो अस्मभ्यम् अस्मभ्यमराचीयात् अराचीयाद्यः अराचीयादित्यराचीयात् यश्च स नः नोद्देशते द्वेषते जनाः जन इति जनाः निन्दाद्यः यो अस्मान् अस्मान् जिप्सात् जिप्साच्च च सर्वम् सर्वम् तम् त्वमस्मसा मस्मसा कुरु कुर्विति गुरु साम् सीतम् मे साम् सीतमिति सम् सीतम् मे ब्रह्म ब्रह्म साम् सीतम् साम् सीतम् वीर्यम् साम् सीतमिति सम् सीतम् वीर्यम् बलम् बलमिति बलम् साम् सीतम् क्षत्रम् साम् सीतमिति सम् सीतम् क्षत्रम् जिष्णु जिष्णु यस्य यस्याहम् अहमस्मि अस्मि पुरोहीतः पुरोहीत इति पुरः हीतः उदेषाम् येषाम् बाहू बाहू अतिरम् बाहू इति बाहू अतिरमुत् उद्वच्चाः वच्चो अथो अथो बलम् अथो इत्यथो बलमिति बलम् क्षिणोमि ब्रह्मणा ब्रह्मणा मित्राम् अमित्रानुत् उन्नयामि नयामि स्वान् स्वाम् अहम् अहमित्यहम् अन्नपतेऽन्नस्य अन्नपत इत्यन्न पते अन्नस्य नः नो देहि ये ह्यनमेवस्य अनमेवस्य शुष्मिनाः शुष्मिन इति शुष्मिनाः प्रदातारम् प्रेति प्रदातारम् तारिषः तारिष ऊर्जम् ऊर्जन्नः
नो देहि देहि द्विपदे द्विपदे चतुष्पदे द्विपदैति द्विपदे चतुष्पदैति चतुः पदे विश्वकर्मणे स्वाहा विश्वकर्मण इति विश्वकर्मणे स्वाहेति स्वाहा पुनस्त्वा पुनरिति पुनः त्वादित्याः आदित्या रुद्राः रुद्रावसावः वसावस्वम् समिन्धताम् इन्धताम् पुनः पुनर्ब्रह्माणाः ब्रह्माणो वसुनीथ वसुनीथ यज्ञैः वसुनीथेति वसु नीथ यज्ञैरिति यज्ञैः कृतेन त्वम् त्वम् तन्वम् तन्वम् वर्धयस्व अर्धयस्व सत्याः सत्याः सन्तु सन्तु यजमानस्य यजमानस्य कामाः कामाः स्वाहा स्वाहि ॐ दृशानो रुक्मः रुक्म उर्व्या उर्व्यावि यद्यवोच् अद्यवोद्धुर्मर्षम् दुर्मर्षमायुः दुर्मर्षमितीतुः मर्षम् आयुश्रिये श्रिये रुचानः रुचान इति रुचानः अग्निरमृताः अमृतो अभवत् अभवद्वयोभिः वयोभिर्यदि वयोभिर्जिवयाः भिः जलेनम् येनम् द्यौः द्यौरजनयति अजनयत् सुरेताः सुरेता इति सुरेताः न क्रोषा सा समानसा न क्रोशसेति न क्रोशसा समानसा विरूपे समानसेति स मानसा विरूपे धापयेते विरूपे इति विरूपे धापयेते शिशुम् धापये एते इति धापये एते इसुमेकम् एताम् समीची समीचीति समीची व्यावाक्षामः रुक्मः रुक्मो अन्तः अन्तर्वी विभाति भाति देवाः देवा अग्निम् अग्निम् धारयन् धारयन् द्रविणोदाः द्रविणोदा इति द्रविणः गाः विश्वाः रूपाणि रूपाणि प्रति रवि मुञ्चते मुञ्चते कविः कविः प्रासावीर् असावीर्भद्रम् भद्रम् द्विपदे द्विपदे चतुष्पदे द्विपद इति द्विपदे चतुष्पद इति चतुः पदे पिनाकम् नाकमक्षते अक्षत् सविता सविता वरेण्यः वरेण्यो नो अनुप्रयाणम् प्रयाणमुषसाः प्रयाणमिति प्रयाणम् उषसो विराजति राजतीति राजति सुवर्णोऽसि सुवर्ण इति सुप्रह्णः असि गरुत्मान् गरुत्मा अग्रस्त्रिवृते त्रिवृत्ते त्रिवृति त्रिवृते ते शिराः शिरो गायत्रम् गायत्रम् चक्षुः चक्षुद्बृहद्रसन्तरे बृहद्रसन्तरे पक्षौ बृहद्रसन्तरे इति बृहते रसन्तरे पक्षौ स्तोमः स्तोम आत्मा आत्मा छन्दाग्नसि छन्दाग्रस्यङ्गानि अङ्गानि यजोग्नषि यजोग्नषि नाम नाम साम साम ते ते तनोः तनोर्वामदेव्यम् वामदेव्यम् यज्ञायज्ञियम् वामदेव्यमिति वाम देव्यम् यज्ञायज्ञियम् पुच्छम् यज्ञायज्ञियमिति यज्ञायज्ञियम् पुच्छम् विष्ण्याः विष्ण्याः सखाः सखाः सुपर्णः सुपर्णोऽसि सुपर्ण इति सुपर्णः असि गरुत्मान् गरुत्मान् दिवम् दिवम् गच्छ गच्छ स्वाहा स्वपद स्वदिति स्वाहा पद विष्णोः विष्णो क्रमाः
क्रमोऽसि असि सपत्नः सपत्नः गायत्रम् सपत्नहेदि सपत्नः गायत्रम् छन्दाः छन्दारोह आरोह लोह पृथिवीम् पृथिवीमनो अनुवी विक्रमस्व क्रमस्वाभिमातिः अभिमातिः त्रयेष्टोभम् अभिमातिहेत्यभिमाति हा त्रयेष्टोभमन्तरिक्षम् त्रयेष्टोभमिति त्रयेष्टोभम् अन्तरिक्षमराजीयतः अराजीयतो हन्ता अराजीयत इत्याराति यतः हन्ता जागतम् जागतम् दिवम् दिवाम् शत्रूयतः शत्रूयतो हन्ता शत्रुयत इति शत्रु यतः हन्तानस्तुभम् आनस्तुभम् छन्दाः आनुस्तुभमित्यानुस्तुभम् छन्द आरोह आरोह रोहदिशाः दिशो नो अनुवि विक्रमस्व क्रमस्वेति क्रमस्व अक्रन्ददग्निः अग्निस्तनयन्निव स्तनयम् निवद्योः स्तनयम् निवेति स्तनयम् इव द्यौ क्षामा क्षामा रेरीहद् रेरीहद्विरुधाः विरुधः समञ्जन् समञ्जन्निति सम् अञ्जन् सद्यो जिज्ञानः जिज्ञानो वि युद्धो अक्षत् अक्षरारोदसी आरोदसी रोदसी भानुनाः रोदसी इति रोदसी भानुनाः भाति भ्रात्यन्तः अन्तरित्यन्तः अग्नेऽभ्यावर्तिन् अभ्यावर्तिन्नभि अभ्यावर्तिन्नित्यभि आवर्तिन् अभिमानः मानी वर्तस्व वर्तस्वायुषा आयुषा वर्चसा वर्चसा प्रजयाः प्रजया धनेन प्रजयेतिप्र जया धनेनेति धनेन संज्ञा मेधयाः मेधया रय्या रय्या कोषेण कोषेणेति कोषेण अग्नेः अङ्गिरः अङ्गिरः शतम् शतम् ते ते सन्तु सन्तावृताः आवृतः सहस्रम् आवृत इत्या वृताः सहस्रम् ते त उपावृताः उपावृत इत्योग आवृताः अधा कोशस्य कोशस्य कोशेन कोशेन पुनः पुनर्नः नो नष्टम् नष्टमागृहि आगृहि कृति पुनः पुनर्नः नो दयिम् दयिमागृहि आगृहि कृति कृति पुनरोद्या ओर्जानि निवर्तस्व वर्तस्व पुनः पुनरग्ने अग्नयुषा युषायुषा आयुषेत्यायुषा पुनरन्नः नः पाहि पाह्याम्हासः आम्हास इत्याम्हासः सहरय्या रय्याणि निवर्तस्व वर्तस्वाग्ने अग्ने पिन्वस्व पिन्वस्व धारया धारयेति धारया विश्वप्स्न्याः विश्वताः विश्वप्स्नेति विश्वस्न्याः विश्वतस्परि परीति परि आत्माहर्षम् आहर्षमन्त्रः अन्तरभूः अभूद्ध्रुवः ध्रुवस्तिष्ठा तिष्ठावीचाचलिः अवीचाचलिरित्यवीचाचलिः द्विषत्वा त्वा सर्वाः सर्वाः वाञ्छन्तु वाञ्छन्तु मा त्वत् त्वद्राष्ट्रम् राष्ट्रमधि अधिभ्रसत् भ्रसदिति भ्रसत् उदुत्तमम् उत्तमम् वरुण उत्तममित्युत् तमम् वरुणपाशम् पाशमस्मत् अस्मदव अवाधमम् अधमम् वि विमध्यमम् मध्यमग्रश्राथाय श्रथयेति श्रथया
अथावयम् वयमादित्य आदित्यम् व्रते व्रते तव तवानागसः अनागसो अदीतये अदीतये श्याम श्यामेति श्याम अग्रे बृहन् बृहन्वृषसाम् उषसा मूर्ध्वः ऊर्ध्वो अस्ताद् अस्थान्यजगन्वान् यज्जगन्वान् तमसः यज्जगन्वानितीः जगन्वान् तमसो ज्योतिषा ज्योतिषागाति आगाति अगादित्यगात् अग्निर्भानुना भानुना ऋषता ऋषता स्वङ्गाः स्वङ्गः जातः स्वङ्ग इति सु अङ्गाः आजातः जातो विश्वाः विश्वा सद्मानि सद्मान्यप्राः अप्रादित्यप्राः सीलत्वम् त्वम् मातुः मातुरस्याः अस्या उपस्थेः उपस्थे विश्वानि उपस्थयित्युव स्थेः विश्वान्यग्ने अग्ने वयुनानि वयुनानि विद्वान् विद्वानिति विद्वान् मयिनाम् तेनाम् तपसा तपसा माच्युषाः अच्युषाभि अभिशोचीः शोचीरन्तः अन्तरस्याम् अस्याग्ने शुक्रज्योतिः शुक्रज्योतिर्वि शुक्रज्योतिरिति शुक्रज्योतिः विभाहि भाहीति भाहि अन्तरग्ने अग्ने रुचा रुचा त्वम् त्वमुखायाः मुखायाः सदने सदने स्वे स इति स्वे तस्यास्त्वम् त्वाम् हरसा हरसा तपन् तपन् जातवेदः जातवेदः शिवः जातवेद इति जातवेदः शिवो भव भवेति भव शिवो भूत्वा भूत्वा मह्यम् मह्यमग्ने अग्ने अथो अथोऽसीद अथो इत्यथो सीद शिवः शिवस्त्वम् त्वमिति त्वम् शिवा कृत्वा कृत्वा दिशाः दिशः सर्वाः सर्वास्त्वम् संयोनिम् योनिमिह इहासदः आसदः असद इत्यासदः दिवस्परि परिप्रथमम् प्रथमम् यज्ञे यज्ञे अग्निः अग्निरस्मद् अस्मद्द्वितीयम् द्वितीयम् परि परि जातवेदाः जातवेदा इति जातवेदाः द्वितीयमप्सु अप्सु रमणाः अप्सित्यप्सु रमणा अजस्रम् रमणा इति लृमणाः अजस्रमिन्धानः इन्धान एनम् एनम् जलते जलते स्वाधीः स्वाधीरिति सु आधीः विद्माते ते अग्ने अग्ने त्रेधा त्रेधा त्रयाणि त्रयाणि विद्मा विद्मादे ते धाम धाम विभृता विभृता पुरुत्रा विभृते दिवि कृता पुरुत्रेति पुरुत्रा विद्मादे ते नाम नाम परमम् परमम् गुहा गुहायते यद्विद्मा विद्मातम् तमुत्सम् उत्संयताः यतः आजगन्थ आजगन्थेत्याह जगन्थ समुद्रे त्वा नमणाः नमणा अप्सु नमणा इति नृमणाः अप्स्वन्तः अप्सित्यपृत्सु अन्तम् नृचक्षाः नृचक्षा ईधे पृचक्षा इति नृचक्षाः ईधे दिवः दिवो अग्ने अग्न ऊढन् ऊढन् नित्योधन् तृतीये त्वा रजसि रजसि तस्थिवाग्नेशम्
तस्थिवाग्वेषमपाम् तस्थिवाग्वेषमिति तस्थि वाग्वेषम् अपामुपस्थे उपस्थे महिषाः उपस्थयित्युप महिषावर्धन् अवर्धन्नित्यावर्धन् श्रीरामोदारः उदारो धरुणाः उदार इत्युत् हारः धरुणोरयीणाम् रयीणाम् मनीषाणाम् मनीषाणाम् प्रात्पानः प्रात्पानः सोमगोपाः प्रात्पान इति प्रात्पानः सोमगोपा इति सोम गोपाः वसुः सूनुः सूनुः सहसः सहसो अप्सु अप्सु राजा अप्सित्यभिसु राजाभिभाति भात्यग्रे अग्रभृषसाम् पृषसामिधानः निधान इति धानः विश्वस्य केतुः केतद्भुवानस्य भुवानस्य गर्भाः गर्भारोदसी आरोदसी रोदसी अपृणात् रोदसी इति रोदसी अपृणाज्जायमानः जायमान इति जायमानः वेलुञ्चीत् शिवद्रिम् अद्रेमभिनते अभिनत्परायम् परायम् जनाः परायम् इति परायम् जनायते यदग्निः अग्निमयजन्त अयजन्त पञ्च पञ्चेति पञ्च ऋषिपामकः पामको अरतिः अरतिः सुमेधाः सुमेधामत्तेषु सुमेधा इति सुमेधाः मत्तेष्वग्निः अग्निरमृताः अमृतोनी विधायि धायीति धायि यत्त्रिधूमम् धूममरुषम् अरुषम् बरिभ्रत् बरिभ्रदुते उच्छुक्रेण शुक्रेण शोचिषा शोचिषाद्याम् द्यामिनक्षन् इनक्षन्नितिनक्षन् यस्ते ते अद्य अद्य कृणवत् कृणवद्भद्रशोचे भद्रशोचे कूपम् भद्रशोच इति भद्र शोचे अकूपम् देव देव घृतवन्तम् घृतवन्तमग्ने घृतवन्तमिति घृतवन्तम् अग्न इत्यग्ने व्रतम् तन्नज अयप्रतरः प्रतरम् वस्याः प्रतरमिति प्रतरम् वस्यो अच्छ अच्छाभि अभिसुम्नम् सुम्नम् देवभक्तम् देवभक्तम् यविष्ठ देवभक्तमिति देवभक्तम् यविष्ठेति यविष्ठ आतम् तम् वज भज सौश्रवसेषु सौश्रवसेष्वग्ने अग्न उक्थ उक्थे उक्थ उक्थ आभज उक्थ उक्थ इत्युक्थे उक्थे आभज भज सस्यमाने सस्यमान इति सस्यमाने प्रियसूर्ये सूर्ये प्रियः प्रियो अग्ना अग्नादवादि भवात्युते उज्जातेन जातेन जिनदत् जिनददुत् उज्जनित्रैः जनित्रैरिति जनित्रैः त्वामग्ने अग्ने यजमानाः यजमाना अनु अनुद्योन् द्योन्विश्वा विश्वावसु वसु दधिरे दधिरे वार्याणि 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 त्वया सह सह द्रवीणम् द्रवीणमिच्छमानाः इच्छमानाम् व्रजम् व्रजम् गोमन्तम् गोमन्तमुषिजाः गोमन्तमिति गो मन्तम् उषिजो वि वौरुः वौरुविति वौरुः अस्ताग्निः अग्निम् नवान् नवाग्ने सुषेवाः सुषेवो वैश्वानरः सुषेव इति सुषेवाः वैश्वानरऋषिभिः ऋषिभिः सोमगोपाः ऋषिभिरित्रिषिभिः सोमगोपा इति सोम गोपाः
అద్వేషే ద్యావాన పృథివీ అద్వేషే ద్యావాన పృథివీ హువేమ ద్యావాన పృథివీ ద్యావాన పృథివీ హువేమ దేవా దేవా భక్త భక్తరయిం రయిమస్మే అస్మే సువీరం అస్మే ఇత్యస్మే సువీరమితి సువీరం ఉదుత్వా మూయిత్యో త్వా విశ్వే విశ్వే దేవా దేవా అగ్నే అగ్నే భరంతు భరంతు చిత్తిభిః చిత్తిభిరిది చిత్తిభిః సమాః నో భవ భవ శివః శివస్త్వం త్వాం సుప్రదీకః సుప్రదీకో విభావసుః సుప్రదీక ఇతి సుప్రదీకః విభావసుదితి విభావసుః ప్రేత్ ఇదగ్నే అగ్నే జ్యోతిష్మాన్ జ్యోతిష్మాన్ యాహి యాహి శివేభిః శివేభిరర్చిభిః అర్చిభిష్ట్వం అర్చిభిరిత్యర్చిభిః త్వమిది త్వం బృహద్భానుభిః బృహద్భిరితి బృహద్భిః భానుభిర్భాసం భానుభిరితి భానుభిః భాసన్ మా హీంసీః హీంసీస్తన్వా తన్వా ప్రజా ప్రజాయితి ప్రజాః ప్రప్రాయం ప్రప్రేతి ప్ర అయమగ్నిః అగ్నిర్భారతస్య భరతస్య సింవే సింవేవి ప్రియత్ యత్సూర్యాః సూర్యో న రోచతే బృహద్ బృహద్భాః భాయితి భాః అభియః యః పూర్వం పూర్వం వృతనాసు ప్రజానాసు తస్థౌ తస్థౌ దీదాయ దీదాయ దేవ్యాః దేవ్యో అతీథిః అతీథిః శివః శివో నాః న ఇతి నః ఆపో దేవీః దేవీ ప్రతి గృహ్ణీత గృహ్ణీత భస్మ భస్మైతత్ ఏతత్ శ్యోనే శ్యోనే కృణధ్వం కృణధ్వాం సురభౌ సురభావు లోకే లోకే తస్మై నమంతాం జనాయ జనాయ సుపత్నీ సుపత్నీయం మాదేవ సుపత్నీరితి సుపత్నీ మాదేవ పుత్రం మాదేవేతి మాత ఇవ పుత్రం బిభృత బిభృతాప్సు అప్సేనత్ అప్సిత్యప్సు ఏన నిత్యేనత్ అప్స్వగ్నే అప్సిత్యప్సు అగ్నే సభీః సధిష్టవ తపసః ఔషధీ ఓషధీరణో అనురుధ్యసే రుధ్యస ఇతి రుధ్యసే గర్భే సన్ సంజాయసే జాయసే పునః పునరితి పునః గర్భో అసి అస్యోషధీనాం ఓషధీనాం గర్భాః గర్భో వనస్పతీనాం వనస్పతీనామితి వనస్పతీనాం గర్భో విశ్వస్య విశ్వస్య భూతస్య భూతస్యాగ్నే అగ్నే గర్భాః గర్భో అపాం అపామాసి అసీత్యసి ప్రసద్య భస్మానా ప్రసద్యేతి ప్రసద్య భస్మానా యోనిం యోనిమపః అపశ్చ పృథివీం పృథివీమగ్నే అగ్న ఇత్యగ్నే సాంసృజ్య మాతృభిః సాంసృజ్యేతి సంసృజ్య మాతృభిష్టం మాతృభిరితి మాతృభిః త్వం జ్యోతిష్మాన్ జ్యోతిష్మాన్ పునః పునరాసదః ఆసదః అసద ఇత్యాసదః పునరాసద్య ఆసద్య సదానం ఆసద్యేత్యాసద్య సదానమపః అపశ్చ పృథివీం పృథివీమగ్నే అగ్న ఇత్యగ్నే శేషే మాతుః మాతుర్యథా యథోపస్థే ఉపస్థేంతః ఉపస్థ ఇత్యుపస్థే అంతరస్యాం అస్యాగ్నే శివతమః
शिवतमयिति शिव रामः बोधा मे मे अस्य अस्य वचनसः वचनसो यविष्ठ यविष्ठ माम् हिष्ठस्य प्रभृतस्य प्रभृतस्य स्वधावः प्रभृतस्येति प्रभृतस्य स्वधाव इति स्वधापः क्रियाति त्वः को अनु अनुत्वः को गृणाति गृणाति वन्दारुः वन्दारुष्टे ते तन्वम् तन्वम् वन्दे वन्दे अग्ने अग्नेत्यग्ने स बोधि बोधिसूरिः सूर्यम् मघवा मघवा वसुपते मघवेति मघ वसुपते वसुदावन् वसुपत इति वसुपते वसुदावन्निति वसुदावन् योध्यस्मत् अस्मद्वेषाग्नेऽसि द्वेषाग्नेऽसीति द्वेषाग्नेऽसि अपेत इतवि वीत इतवि विच च सर्पता सर्पता ताः अतो ये येऽत्र अत्रस्था सपुराणाः पुराणा ये च नूतनाः नूतना इति नूतनाः अदाद्यमः यमोऽवसानम् अवसानम् पृथिव्याः अवसानमित्यवसानम् पृथिव्या अक्रम् अक्रम् इमम् इमम् पितराः पितरो लोकम् लोकमस्मै अस्मायित्यस्मै संज्ञानमसि संज्ञानमिति संज्ञानम् असि कामधरणम् कामधरणम् मयि कामधरणमिति कामधरणम् मयि ते ते कामधरणम् कामधरणम् भूयात् कामधरणमिति कामधरणम् भूयादिति भूयात् अग्ने अध्वस्मा भस्मासि अस्यग्नेः अग्ने पुरीशम् पुरीशमसि असीत्यसि चितश्चा सपरिचिताः परिचिता ऊर्ध्वचिताः परिचित इति परिचिताः ऊर्ध्वचितश्रयध्वम् ऊर्ध्वचित इत्योर्ध्वचिताः श्रयध्वमिति श्रयध्वम् अयाम् सः सो अग्निः अग्निर्यस्मिन् यस्मिन् सोमम् सोममिन्द्राः इन्द्रस्सुतम् सुतम् ददे ददे जठरे जठरे वावसानः वावसान इति वावसानः सरस्रियम् वाजम् वाजमत्यम् अत्यम् न सत्यम् सत्यम् ससवान् ससवान् सन् ससवानिति ससवान् सन् सूयसे सूयसे जातवेदः जातवेद इति जातवेदः अग्नेयते यत्ते ते दिवि दिविवर्चाः वर्च पृथिव्याम् पृथिव्यायते यदोषाधीषु ओषाधीष्वप्सु अप्स्वायजत्र अप्सित्यवे सो आयजत्र यजत्रेति यजत्र तेनान्तरिक्षम् अन्तरिक्षमुरु उर्वाहातन्थ आततन्त्रत्वेषः आततन्त्रेत्याः ततन्थ त्वेषः सः स भानुः भानुरन्नवः अन्नवो निचक्षाः निचक्षा इति चक्षाः अग्ने दिवः दिवो अन्नम् अन्नमच्छा अच्छादिघासि जिघास्यच्च अच्छा देवान् देवाम् ऊजिषे ऊजिषे जिष्ण्याः जिष्ण्याये यैति ये या रोचने रोचने परस्तात् परस्तात् सूर्यस्य सूर्यस्य याः याश्च तावस्तात् अवस्तादुपतिष्ठन्ते उपतिष्ठन्तापाः उपतिष्ठन्त इत्योपतिष्ठन्ते आप इत्यापाः पुरेष्यासो अग्नयः
అగ్నయ ప్రావణేభిః ప్రావణేభిః సజోషసః ప్రవణేభిరితి ప్రవణేభిః సజోషసైతి సః జోషసః క్షుమన్వానై యజ్ఞం యజ్ఞమద్రుహాః మద్రుహో నమీవాః అనమీవాయుషాః ఇషో మహీః మహీరితి మహీః ఋలామగ్నే అగ్నే బృహదాంసం పురుదాంసాం శనిం పురుదాంసమితి బృహదాంసం శనింగోః గోః శశ్వత్తమం శశ్వత్తమాం హవమానాయ శశ్వత్తమమితి శశ్వత్ తమం హవమానాయ సాధ సాధేతి సాధ స్యాన్నాః నశూనుః శూనుస్తనాయః తనయో విజావాః విజావాగ్నే విజావేతి విజావా అగ్నేసా సాతే తే సుమతిః సుమతిర్భూతు సుమతిరితి సుమతిః భూత్వస్మే అస్మే ఇత్యస్మే చిదసి అసితయా తయా దేవతయా దేవతయాంగిరస్వత్ అంగిరస్వద్ధ్రువా ధ్రువాసీద సీద పరిచిత్ పరిచిదసి పరిచిది పరిచిత్ అసితయా తయా దేవతయా దేవతయాంగిరస్వత్ అంగిరస్వద్ధ్రువా ధ్రువాసీద సీదేతి సీద లోకం ప్రేణ ఋణఛిద్రం ఛిద్రం ప్రేణ ఋణాథో అథో సీద అథో ఇచ్చతో సీతద్ధ్రువా ధ్రువాత్వం త్వమితి త్వం ఇంద్రాగ్ని ఇంద్రాగ్ని ఇది ఇంద్రాగ్ని త్వా బృహస్పతిః బృహస్పతిరస్మిన్ అస్మిన్ యోనౌ యోనాః అశీషదన్ అశీషదన్నిత్యశీషదన్ తాస్య అస్య సూదదోహసః సూదదోహసః సోమం సూదదోహస ఇది సూద దోహసః సోమగ్రశ్రీణంతి శ్రీణంతి కృష్ణాయః కృష్ణాయైతి కృష్ణాయః జన్మం దేవానాం దేవానాం విషాః విషస్త్రిషు త్రిష్వారోచనే ఆరోచనే రోచనే దివః దివైతి దివః ఇంద్రం విశ్వాః విశ్వాః అవీవృథం అవీవృథం సముద్రవ్యాచసం సముద్రవ్యాచసం గిరాః సముద్రవ్యాచసమితి సముద్ర వ్యాచసం గిరయితి గిరాః రచితామాం రథీనాం రచితామమితి రచితామం రథీనాం రాజానాం రథీనామితి రథీనాం రాజానాగ్ సత్పాతిం సత్పాతిం పతిం సత్పాతిమితి సత్పాతిం పతిమితి పతిం సమీతం ఇతాం సం సంకల్పేథా అల్పేథాగ్నే సంప్రీయౌ సంప్రీయౌ రోజిష్ణో సంప్రీయాయితి సంప్రీయౌ రోజిష్ణో సుమనస్యమానౌ రోజిష్ణో ఇది రోజిష్ణో సుమనస్యమానాయితి సుమనస్యమానౌ ఇషమూర్ధ్యం ఊర్ధ్యమభి అభిసంవసానౌ సంవసానాయితి సంవసానౌ సంవాం వాం మనాగ్నసి మనాగ్నసి సం సంవ్రత దతాసం సముచిత్తాని చిత్తాన్యాకారం ఆకారం అకరమిత్యాకరం అగ్నే పురేష్యా పురేష్యాధిపాః అధిపాభావ అధిపాయిత్యధి పాః భవత్వం త్వన్నాః నైషం ఇషమోర్జం ఓర్జం యజమానాయ యజమానాయ దేహి దేహీతి దేహి అగ్నేత్వం త్వం పురేష్యాః పురేష్యోరయిమాన్ రయిమాన్ పుష్టిమాన్ రయిమానితి రయిమాన్ పుష్టిమా అసి పుష్టిమానిది పుష్టి మాన్ అసీత్యసి శివా కృత్వా కృత్వా దిశాః
దిశ సర్వాః సర్వాస్వం స్వయోనిం యోనిమిహ ఇహాసదః ఆసదః అసదయిత్యాసదః మాతేరా పుత్రం మాతేరేతి మాతా ఇవ పుత్రం పృథివీ పృథివీ పురీష్యం పురీష్యమగ్నిం అగ్నిగస్వే స్వే యోనౌ యోనా అభాః అభాదుఖా ముఖేత్యుకా ఆం విశ్వైః విశ్వైర్దేవైః దేవైర్ఋతుభిః ఋతుభిః సంవిధానః ఋతుభిర్క్రతుభిః సంవిధాన ప్రజాపతిః సంవిధాన ఇతి సంవిధానః ప్రజాపతిర్విశ్వకర్మా ప్రజాపతిరితి ప్రజాపతిః విశ్వకర్మావి విశ్వకర్మేతి విశ్వకర్మా విముంచతు ముంచత్మితి ముంచతు అసంవంతమయజమానం అయజమానమిచ్ఛా ఇచ్ఛస్తేనస్య సేవస్యేత్యా ఇత్యామను అన్వీహి విహితస్కారస్య తస్కారస్యేతి తస్కారస్య అన్యమస్మదే అస్మదిచ్ఛా ఇచ్ఛసా సాదే తయిత్యా ఇత్యా నమః నమో దేవి దేవి నిర్వృతే నిర్వృతే తుభ్యం నిర్వృతీని కృతే తుభ్యామస్తు అస్తిత్యస్తు నమస్సు సుదే తే నిర్వృతే నిర్వృతే దిగ్మతేజః నిర్వృతీని కృతే దిగ్మతేజో యస్మయం దిగ్మతేజైరి దిగ్మ తేజః అయస్మయం వి విచేత బ్రంథం బ్రంథమేతం ఏతమిత్యేతం తమేనత్వం త్వయంజా యంజా సంవిధాన సంవిధానోత్తమే సంవిధానేతి సంవిధాన ఉత్తమే నాకే ఉత్తమ ఇత్యుత్తమే నాకే అధి అధిరోహయ రోహయైనం ఏనమిత్యేనం యస్యాస్తే తే భూతే ఘోర ఆసన్ ఆసన్ జుభోమి జుభోమ్ బంధానాం బంధానామవసర్జనాయ అవసర్జనాయేత్యవ సర్జనాయ యాం త్వాజనాః జనో భూమిః భూమిరితి ఇది ప్రమందతే ప్రమందతే నిర్వృతిం ప్రమందతైతి ప్రమందతే నిర్వృతిం త్వా నిర్వృతిమితి నిహితిం త్వాహం అహం పరి పరి వేద వేద విశ్వతాః విశ్వతైతి విశ్వతాః యంద్రే రే దేవీ దేవీ నిర్వృతిః నిర్వృతిరాపబంధ నిర్వృతిరితి నిహితిః ఆపబంధపాశం ఆపబంధేత్యా బబంధ పాశం గ్రీవాసు గ్రీవాస్వవిచృత్యం అవిచృత్యమిత్యవిచృత్యం క్రందే దేవీ విశ్యామి శ్యాంజాయుషః ఆయుషో నమధ్యాదే మధ్యాదథ అథైతం ఏతం పితుం పితుమద్ధి అద్ధి ప్రసూత ప్రసూతీ ప్రసూత నమో భూత్రీ భూత్రీయా ఏదం ఇదం చకార చకారేతి చకార నివేశన సంగమాన నివేశన ఇతి నివేశన సంగమానో వసూనా సంగమాన ఇతి సంగమాన వసూనా విశ్వా విశ్వారూపా రూపాభి అభిచష్టే చష్టే సచీభిః సచీభిరితి సచీభిః దేవైవ సవిత దేవైవేతి దేవః ఇవ సవిత సత్యధర్మా సత్యధర్మేంద్రాః సత్యధర్మేతి సత్యధర్మా ఇంద్రో నతస్థౌ తస్థౌ సమరే సమరే ప్రతీనాం సమర ఇతి సమరే
పథీనామితి పథీనా శ్రీవాహాయుంజంతి యుంజంతి కవయా కవయో యుగా యుగావీ ఇతన్వతే తన్వతే పృథక్ పృథగితి పృథక్ ధీరా దేవేషు దేవేషు సున్నయా సున్నయేతి సున్న యా యునక్తశీరా శీరావీ యుగా యుగాతమధ్వం ప్రమధ్వం కృతే కృతే యోనౌ యోనౌ వపత వపతేహ ఇహ బీజం బీజమిది బీజం గిరాచ స సృష్టి సృష్టి సభారా సభారా అసత్ సభారా ఇది స భారా అసన్న నో మేదీయ మేదీయే యత్సన్యా సృణ్య పక్వం పక్వమేయాదే ఏయాదిదీయాత్నాంసు సుపాలా పాలాదీ విక్రీషన్తు క్రిషన్తు భూమి భూమీం సునం సునం కీనాశా కీనాశా అభి అభియంతు జంతు వాహై వాహైరితి వాహై సునాశీరా అభిషా అభిషాతోషమానా తోషమానా సువిప్లా సువిప్లా ఓషధీ సువిప్లా ఇది సువిప్లా ఓషధీ కర్తం కర్తమస్మే అస్మే ఇత్యస్మే ఘృతేన సీతా సీతా మధూనా మధూనా సం సమజ్జతాం అజ్జతాం విశ్వై విశ్వైర్దేవై దేవైరనుమత అనుమత మరుద్భిః అనుమతేత్యను మత మరుద్భిరితి మరుద్భిః ఊర్జస్వతీ వయసా వయసా బింబమానా బింబమానాస్మాన్ అస్మాన్ సీతే సీతే వయసా వయసాభి అభ్యావృత్స్వా ఆవృత్స్వా వవృత్స్వేతి వవృత్స్వా రాంగం పవీరవతే పవీరవత్ సుషేవం సుషేవాం సోమమిత్సరు సుషేవమితి సుసేవం సోమమిత్సరితి సోమపి సరు తదుతే ఉద్వ్రపతి వపతి గాం గామవిం అవిం ప్రపర్యం ప్రపర్యం లిం ప్రపర్యమితి ప్రపర్యం చీవరీం పీవరీయం ప్రస్థావతి ప్రస్థావద్రథవాహనం ప్రస్థావతి ప్రస్థావతి రథవాహనమితి రథ వాహనం కామం కామదుహే కామదుహే దుక్ష కామదుఘైతి కామ దుఘే దుక్షమిత్రాయ మిత్రాయ వరుణాయ వరుణాయ చేతి ఇంద్రాయాశ్విభ్యాం అశ్విభ్యాం పూష్ణే అశ్విభ్యామిత్యశ్విభ్యాం పూష్ణే ప్రజాభ్యః ప్రజాభ్యోషజీభ్యః ప్రజాభ్యైతి ప్రజాభ్యః ఓషధీభ్యోషధీభ్యః విముచ్యధ్వం ముచ్యధ్వమగ్న్యాః అగ్న్యా దేవయానాః దేవయానా అగమ్మా దేవయానా ఇతి దేవయానాః అగమ్మ తమసః తమసస్పారం పారమస్యా అస్యేత్యస్యా జ్యోతిరాపామ ఆపామేత్యాపామ సజోరబ్ధాః సజోరితి సజ్జూః అబ్ధో అయవోభిః అయవోభిరుషాః అయవోభిరిత్యయవః భిః ఉషా అరుణీభిః అరుణీభిరిత్యరుణీభిః సజోషసా అశ్వినా సజోషసీతి సజోషసౌ అశ్వినా దాంసోభిః దాంసోభిః శూరాః దాంసోభిరితి దాంసాః భిః శూర ఏతసేన ఏతసేన వైశ్వానరః వైశ్వానర ఇళయా ఇళయా భృతేన భృతేన స్వాహా స్వాహేతి స్వాహ